आदित्य द्वादश नाम स्तोत्रम्। एकचक्रो रथो यस्य दिव्यः कनकभूषणः स मे भवतु सुपीतः पञ्चहस्तो दिवाकरः। आदित्यः प्रथमं नामं द्वितीयं तु दिवाकरः तृतीयं भास्करः प्रोक्तं चतुर्थं तु प्रभाकरः पंचमं तु सहस्रांशुः षष्ठम चैव त्रिलोचनः सप्तमं हरिदस्वश्च अष्टमं तु विभावशुः नवमं देनकृत् प्रोक्तं दशमं द्वादशात्मकः एकादशं त्रयीमूर्तिर्द्वादशं सूर्य एव च द्वादशादित्यनामानि प्रातः काले पठेन्नरः दुःखप्रणाशनं चैव सर्वदुःखं च नश्यति। इति श्री आदित्य द्वादश नाम स्तोत्रम्।